अथ श्रीनृसिंहनमस्कारस्तोत्रम्। वज्रकाय सुरश्रेष्ठ चक्राभयकर प्रभो वरेण्य श्रीप्रद श्रीमन् नरसिंह नमोऽस्तु ते। कलात्मन् कमलाकान्त कोटिसूर्यसमच्छवे रक्तजिह्वविशालाक्ष तीक्ष्णदंष्ट्र नमोऽस्तु ते। दीप्तरूपमहाज्वाल प्रह्लाद वरदायक ऊर्ध्वकेशद्विजप्रेष्ठ शत्रुञ्जय नमोऽस्तु ते। विकटव्याप्तभूलोक निजभक्तसुरक्षक मन्त्रमूर्ते सदाचारी विप्रपूज्य नमोऽस्तु ते। अधोक्षजसुराराध्य सत्यध्वजसुरेश्वर देवदेव महाविष्णो जरान्तक नमोऽस्तु ते। भक्तिसन्तुष्टशूरात्मन् भूतपालभयङ्कर निरहङ्कार निर्माय तेजोमय नमोऽस्तु ते। सर्वमङ्गल सर्वेश सर्वारिष्टविनाशन वैकुण्ठवास गम्भीर योगीश्वर नमोऽस्तु ते। इति श्रीनृसिंहनमस्कारस्तोत्रम्।